त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे सुगन्धिं यजामहे त्र्यम्बकं यजामहे सुगन्धिं त्र्यम्बकमिति त्र्यम्बकं यजामहे सुगन्धिं यजामहे सुगन्धिं पुष्टिवर्धनं सुगन्धिं यजामहे सुगन्धिं पुष्टिवर्धनं सुगन्धिं पुष्टिवर्धनं सुगन्धिं पुष्टिवर्धनं सुगन्धिमिति सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनं उर्वारुकमिव बन्धनादुर्वारुकमिव बन्धनान् मृत्योर्बन्धनादुर्वारुकमिव बन्धनान् मृत्योः उर्वारुकमिवेत्युर्वारुकम् इव बन्धनान् मृत्योर्बन्धनान् मृत्योर्मुक्षीड मृत्योर्बन्धनान् मृत्योर्मुक्षीड मामुक्षीड मृत्योर्मुक्षीड मुक्षीड मामृतादमृतान् मामुक्षीड मामृतादमृतान् मामृतात् अमृतादित्यमृतात् ओ